अघोरे एभ्य अघोरे एभ्यो थघोरे एभ्यो थघोरे एभ्यो अघोरे एभ्य अघोरे एभ्यो थघोरे एभ्यो थघोरे एभ्यो अघोरे एभ्य थघोरे एभ्य अघोरे एभ्यो थघोरे एभ्यो अघोरे एभ्य थघोरे एभ्य अघोरे एभ्यो थघोरे एभ्यो अघोरे एभ्य थघोरे एभ्य अघोरे एभ्यो थघोरे एभ्यो घोर घोर तरेभ्यः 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 अघोरे एभ्य अघोरे एभ्य घोर घोर तरेभ्यः अघोरे एभ्यो थघोरे एभ्यो घोर घोर तरेभ्यः अघोरे एभ्य थघोरे एभ्य घोर घोर तरेभ्यः अघोरे एभ्यो थघोरे एभ्यो घोर घोर तरेभ्यः अघोरे एभ्य थघोरे एभ्य घोर घोर तरेभ्यः अघोरे एभ्यो थघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यस् सर्वे एभ्यस् सर्वे एभ्यस् सर्वे एभ्यस् सर्वे एभ्यस् सर्वे एभ्यस् सर्व सर्वे एभ्यो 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 सर्वे एभ्यस् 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 सर्व सर्वे एभ्यो नमस्ते अस्तु नमस्ते अस्तु नमस्ते अस्तु नमस्ते अस्तु रुद्ररूपेभ्यः रुद्ररूपेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः सर्वे एभ्यः सर्व सर्वे एभ्यो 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 नमस्ते अस्तु रुद्ररूपेभ्यः अघोरे एभ्यो अघोरे एभ्यो घोर घोर
सर्वेभ्यः सर्वे एभ्यः सर्व सर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः अघोरे एभ्यो अघोरे एभ्यो घोरघोरधरेभ्यः सर्वे एभ्यः सर्व सर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः अघोरे एभ्यो अघोरे एभ्यो घोरघोरधरेभ्यः सर्वे एभ्यः सर्व सर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे तत्पुरुषाय विद्महे तत्पुरुषाय विद्महे तत्पुरुषाय विद्महे तत्पुरुषाय विद्महे तत्पुरुषाय विद्महे महादेवाय धीमहि महादेवाय धीमहि महादेवाय धीमहि महादेवाय धीमहि महादेवाय धीमहि महादेवाय धीमहि तत्पुरुषाय विद्महे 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 महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् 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 तत्पुरुषाय विद्महे महादेवाय धीमहि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अघोरे एभ्यो अघोरे एभ्यो घोरघोरधरेभ्यः सर्वे एभ्यः सर्व सर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्व विद्यानां ईशानः सर्वविद्यानाम्
ईशान सर्व विद्यानामीश्वर सर्व भूतानाम ईशान सर्व विद्यानामीश्वर सर्व भूतानाम ईशान सर्व विद्यानाम ईश्वर सर्व भूतानाम ईशान सर्व विद्यानामीश्वर सर्व भूतानाम ईशान सर्व विद्यानाम ईश्वर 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 सर्व भूतानाम ब्रह्माधिपतिर् ब्रह्माधिपतिर् ब्रह्मा शिवो मे अस्तु सदा शिवो ब्रह्मा शिवो मे अस्तु सदा शिवो ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ईशान सर्व विद्यानामीश्वर सर्व भूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ईशान सर्व विद्यानामीश्वर सर्व भूतानां ईशान सर्व विद्यानामीश्वर सर्व भूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो अघोरेभ्यो रघोरेभ्यो घोर घोर दरेभ्यः सर्वेभ्यः सर्व शर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्व विद्यानामीश्वर सर्व भूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यबाहवे हिरण्यवर्णाय
नमो हिरण्यबाहवे हिरण्यवर्णाय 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 हिरण्यरूपाय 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 हिरण्यवर्णाय हिरण्यरूपाय हिरण्यवर्णाय हिरण्यरूपाय नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये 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 नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये उमापतये अम्बिकापतये उमापतये अम्बिकापतये उमापतये हिरण्यपतये अम्बिकापतये उमापतये हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः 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 उमापतये पशुपतये नमो नमः उमापतये पशुपतये नमो नमः उमापतये पशुपतये नमो नमः उमापतये पशुपतये नमो नमः हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः ऋतगुं सत्यं परम् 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 ब्रह्मपुरुषम् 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 कृष्णपिङ्गलम् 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 ऋतगुं सत्यं परं ब्रह्मपुरुषं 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 कृष्णपिङ्गलम्
ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः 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 ऊर्ध्वरेतम् विरूपाक्षम् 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 विश्वरूपाय वै नमो नमः ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः ॐ निधनपदये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गज्ञस्थापयति पाणिमन्त्रं पवित्रम् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भव स्व माम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोत्मनाय नमः अघोरेभ्यो सघोरेभ्यो घोर
सर्वेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदये अम्बिकापदय उमापदये पशुपदये नमो नमः ऋतुकुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् उद्धरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः ॐ शान्ति शान्ति शान्तिः।